శ్రీ శ్రీ శనివజ్రపంజర కవచం. నీలంబర నీలబాబు కిరీటి గిర్ధస్థితాష్టకర ధనుష్మాన్ చతుర్భుజ సూర్యశ్రుత ప్రసన్న సదా మమ సద వరద ప్రశాంతతః. బ్రహ్మ ఉవాచ. శృణుధ్వం ऋषयः सर्वे शनिभिराहरं महत् कवचं शनिराजस्व शौरैरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरपृथाकारं सर्वसौभाग्यदायकम्. अथ श्री शनिवज्रपञ्जर कवचम्. ॐ श्री शनैश्चर पातु फालं मे सूर्यनन्दनः नेत्रे छायाध्वज पातु पातु कर्णौ जमानुजा नाशं वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्टकश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदा वक्षः पातु जमभ्राता कुक्षिं पक्वा शितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा ऊरुममं ताकः पातु यनुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गौ पङ्गानि सर्वाणि रक्षन् मे सूर्यनन्दनः. इत्थेतत् कवचं दिव्यं पठेत् सूर्यश्रुतयस्वया न तस्य जायते पीडा प्रीता भवति सूर्यजः. व्ययजन्म द्वितीयस्था मृत्युस्थानगतोऽपि वा कलत्रस्था गतवापि सुप्रतिस्तु सदा शनिः अष्टमस्थ सूर्यश्रुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडाजायते कच्चित्. इत्थेतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा ददास अष्टमजन्मस्था दशन्नाशायते सदा जन्मलग्नस्थितं दोषं सर्वन्नाशायते प्रभु. नीलम्बर नीलबाबु किरीटी गिर्धस्थिताष्टकर धनुष्मान् चतुर्भुज सूर्यश्रुत प्रसन्न सदा मम सद वरद प्रशांततः. ब्रह्म उवाच. शृणुध्वं ऋषयः सर्वे शनिभिराहरं महत् कवचं शनिराजस्व शौरैरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरपृथाकारं सर्वसौभाग्यदायकम्. अथ श्री शनिवज्रपञ्जर कवचम्. ॐ श्री शनैश्चर पातु फालं मे सूर्यनन्दनः नेत्रे छायाध्वज पातु पातु कर्णौ जमानुजा नाशं वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्टकश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदा वक्षः पातु जमभ्राता कुक्षिं पक्वा शितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा ऊरुममं ताकः पातु यनुयुगं तथा पादौ मन्दगतिः
पातु सर्वाङ्गं पातु पिप्पलः अङ्ग उपाङ्गानि सर्वाणि रक्षन् मे सूर्यनन्दनः इत्थेतत् कवचं दिव्यं पठेत् सूर्यसुतैश्वर्या न तस्य जायते पीडा प्रीता भवति सूर्यजः जन्मद्वितीयस्था मृत्युस्थानगतापि वा कलत्रस्थागता वापि सुप्रतिस्तु सदा शनिः अष्टमस्थ सूर्यसूते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडाजायते कच्चित् इत्थेतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा ददास अष्टमजन्मस्था दशन्नाशायते सदा जन्मलग्नस्थितं दोषं सर्वन्नाशायते प्रभु इति श्रीब्रह्माण्डपुराणे नारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्।